हरि ओम् नमः सर्वेभ्यः। अद्य श्रीमद्भगवद्गीतायाः प्रथमभागस्य 12. दिनं 35तमः श्लोकः। एतानहन्तुम् इच्छामि घ्नतोऽपि मधुसूदन अपि त्रैलोक्यराज्यस्य हेतो किं नु मही कृते। पदच्छेदः। एतान् न हन्तुम् इच्छामि घ्नतः अपि मधुसूदन अपि त्रैलोक्यराज्यस्य हेतोः किं नु मही कृते। अत्र घ्नतो अपि तत्र विसर्गस्य उत्वं भवति, पुनः गुणादेशः, पुनः तत्र पूर्वरूपसन्धिः भवति। अत्र अन्वयं पश्यामश्चेत् हे मधुसूदन इति उच्यते। अत्र पुनः कृष्णस्य नाम एव हे मधुसूदन। अत्र इच्छामि इति क्रियापदं। कः अथवा कः इच्छामि, अहम् इच्छामि, अहम् इति कर्तृपदम्, अहं न इच्छामि इति वाक्यम्। अत्र अहं किं कर्तुं न इच्छामि, अहं हन्तुं न इच्छामि। कान् अथवा किं हन्तुं न इच्छामि, एतान् हन्तुं न इच्छामि। अत्र एतान् हन्तुं न इच्छामि। अत्र ये घ्नतः अपि तद् अधुना त्यजामः। अत्र त्रैलोक्यराज्यस्य हेतोः एतान् हन्तुं न इच्छामि। एतान् इत्यत्र धार्तराष्ट्रान् हन्तुं न इच्छामि। अत्र केन कारणेन अहं न हन्तुं न इच्छामि, त्रैलोक्य क्षम्यतां, देयर इज अ टाइपो। सो त्रैलोक्य राज्यस्य कारणेन अहम् एतान् हन्तुं न इच्छामि। त्रयाणां लोकानां राज्यमपि भवति इति कारणेन अहम् एतान् धार्तराष्ट्रान् हन्तुं न इच्छामि। अत्र पुनः घ्नतः अपि इत्यत्र घ्नतः एतत्तु तान्तं रूपमिव भासते, यथा कृतः इतिवत् तथा भासते, परन्तु घ्नतः इत्येतत्तु शत्रान्तं रूपं भवति। अत्र वर्तमानकालार्थे हन् धातोः शत्रुप्रत्यये कृते अत्र घ्नत् इति प्रातिपदिकं सिद्ध्यति। तत्र हन्ति इत्यस्य बहुवचनरूपं घ्नन्ति इति भवति। अतः शत्रुरूपं सर्वदा बहुवचनरूपम् अनुसरति इति कारणेन घ्नत् इति प्रातिपदिकं भवति। घ्नन् इति प्रथमा एकवचनान्तं रूपं भवति। घ्नन्, घ्नतौ, घ्नतः इति रूपाणि। अत्र घ्नतः इत्युक्ते अत्र घ्नन् नाम हन्ता इति अर्थः। यः हननं करोति सः घ्नन् इति उच्यते। तस्य बहुवचनं हन्तारः, ये हननं कुर्वन्ति ते घ्नतः इति। अतः अत्र घ्नतः इत्येतत्तु ताप्रत्ययान्तरूपं नास्ति, अत्र शत्रान्तं रूपं भवति। अत्र घ्नतः इत्येतत्तु धार्तराष्ट्राणां विशेषणं भवति। अत्र धार्तराष्ट्राः घ्नतः सन्ति। घ्नतः इत्युक्ते हन्तारः सन्ति, ते हननं कुर्वन्ति इति अत्र भावः। अत्र हननं कुर्वन्ति नाम अत्र सम्प्रति कुर्वन्ति वा न, तथा न, अत्र हननं कर्तुं सिद्धाः सन्ति इति तत्र भावः। अत्र घ्नतः नाम हननं कर्तुं सिद्धाः भवन्ति, अतः हननं कुर्वन्ति तथापि स्वीकर्तुं शक्नुमः। अतः अत्र किम् उच्यते, ते घ्नतः भवन्ति चेदपि एतान् हन्तुं न इच्छामि। Even if they are killing, even then I am not interested to fight. So यद्यपि ते घ्नतः सन्ति तथापि अहं एतान् हन्तुं न इच्छामि। पुनः अत्र केन कारणेन, त्रैलोक्य राज्यस्य हेतोः अपि हेतोः एतान् हन्तुं न इच्छामि। So even if they are going to kill, I'm not going to fight for the reason of getting lordship over all three lokas. So even if
अत्र त्रैलोक्यराज्यम् अत्र युद्धस्य फलं भवति वा इति चेत् तथा न उच्यते। अत्र युद्धस्य फलं तु तत्र धर्मस्य जयः पुनः क्षेत्रस्य राज्यं तदेव तत्र युद्धस्य फलं भवति। परन्तु अत्र त्रैलोक्यराज्यस्य हेतोः इति कारणे इत्येतेन किम् उच्यते, यद्यपि त्रयाणां लोकानां राज्यस्य प्राप्तिः भवति एतेन युद्धेन, तथापि तेन कारणेन अपि अहं हन्तुं न इच्छामि, यद्यपि ते सर्वे अपि हन्तारः सन्ति इति अर्थः। Even if they are all ready to kill me, even if I get all adipatitvam of all three lokas, I am not ready to fight. तथा भावः। इदानीं किं नु मही कृते? अत्र मही कृते, अत्र मह्याः कृते, for the sake of the earth. So I am not ready to fight even if I get all three lokas. Then what is there with earth? So why I am going to fight for earth? So kim nu mahi krite तथा। So मह्याः कृते किमर्थं मया युद्धं करणीयम्? अहं त्रयाणां लोकानां प्राप्तौ अपि युद्धं कर्तुं न सिद्धः अस्मि। तर्हि अहं मह्याः कृते युद्धं अहं कथं करोमि अथवा अहं कर्तुं न इच्छामि इत्यत्र अयं भावः विद्यते। अत्र विशेषः कश्चन विद्यते। अत्र कैमुतिकन्यायः अत्र दृश्यते इति उच्यते। अत्र कैमुतिकन्यायः नाम एतत् बहु प्राप्तौ अपि अहम् एतत् युद्धं कर्तुं न इच्छामि, तर्हि अल्पप्राप्त्यर्थम् अहं किमर्थं करोमि? So when it is not possible because of the bigger thing, with the smaller thing, why we can expect it to happen? So if you have such an example anywhere, that is actually called as कैमुतिक न्यायः। इत्युक्ते त्रयाणां लोकानां प्राप्तौ अपि युद्धं कर्तुं न इच्छामि, किम् उत मह्याः कृते इति अर्थः। अत्र किम् उत इति प्रयोगः दृश्यते, अतः एव तस्य भावेन कैमुतिकन्यायः इति उच्यते। तत्र सायं कश्चन विशेषः अत्र दृश्यते। नमस्ते आचार्य। नमस्ते। ज्ञतः इति अस्ति खलु, तत्र ज्ञतः इति एकवचने अस्ति खलु? ज्ञतः न बहुवचनं। घ्नत् इति प्रातिपदिकं, तकारान्तं प्रातिपदिकं। कथं ज्ञतः बहुवचने? बहुवचने घ्नतः इति बहुवचनं, एकवचने घ्नन् इति एकवचनं। गच्छन्, गच्छन्तौ, गच्छन्तः। अत्र घ्नन्, घ्नतौ, घ्नतः। ज्ञतौ ज्ञतः वा? अस्तु अस्तु, अवगम्यते वा? कीदृशम् अहम् इति शिक्षा स्तरे आसीत्, कीदृशः अहं ज्ञतः अपि एवं दत्तमस्ति महोदय तत्र। No, if it is hatah, that is correct. If it is hatah, it can go as a viशेषणं for Arjuna. Oh. If it is a hatha, you have to see my typing here. So gnan, gnatau, gnataha is the shatranta rupam. Hataha is the ta pratyanta rupam. So hato api madhusodana, then whatever you are saying is correct. But here gnato means it is shatranta rupam. Oh, hatah. हतः इत्यपि शत्रु प्रत्ययः। हतः is a ता प्रत्यांत रूपम, गतः इति वत्। So even if I am it's a karmani, hatah, if it is a hatah, it is a ta pratyanta rupam, it gives a meaning of karmani. Like even if I get killed, tatha arthah bhavati. Paranthu atra ghnato api, even if they are killing, tatha arthah bhavati. अत्र मम सन्देहः अस्मिन् श्लोके नास्ति महोदय, पूर्वस्मिन् श्लोके आसीत्, अहं त्यक्तवती, इदानीं पृच्छामि वा महोदय? आमां पृच्छताम्। अत्र प्राणान् धनानि च त्यक्त्वा समागताः इत्यत्र किमर्थम् अतत्वा प्रत्ययः महोदय? अत्र युद्धात् पूर्वमेव सर्वं अस्ति खलु, युद्धस्य समनन्तरं नास्ति, अतः हन्तुम् प्राणान् त्यक्तुमेव ते सिद्धः खलु, किमर्थम् अत्र प्राणान् त्यक्त्वा इति अस्ति? अत्र कश्चन विशेषः पुनः वर्तते। त्वा प्रत्ययः कदाचित् तुमुनर्थे अपि भवति। अत्र
this is not actually taught in our earlier lessons. Atra it's also given in the commentaries. त्यक्तुम् इति वक्तव्ये त्यक्त्वा इति त्वा प्रत्ययेन प्राणादित्यागसाधने समरे प्रवृत्ति इति इत्युक्ते त्यक्तुम् इत्यस्मिन् अर्थे तत्र त्वा प्रत्ययः. So what we studied was the standard one, but these are all the special applications where twa is used in the meaning of vadtuman. अस्तु महोदय. Yeah, अस्तु. इदानीं मम संशयः एवम्, अर्जुनः द्रोणाचार्यसमीपे ज्ञानं प्राप्तवान् या अन्य गुरूणां तत्रापि गत्वा ग्रन्थानां विषयं वा सम्पूर्णज्ञानं प्राप्तवान् इति अहं चिन्तयामि. अतः सः ज्ञानी. ज्ञानी इत्युक्ते रागद्वेष ये द्वन्द्व विषयं सः उपरि इदानीं तिष्ठति इति चिन्तयित्वा सः इदानीं स्वबन्धवान् दृष्ट्वा किमर्थम् एतद् जितेन्द्रियः एव तस्य विशेषणम् अपि साधितवान्, परन्तु अत्र अस्य रागः उच्चस्तरे गतः. इदानीं सः प्राणमपि दातुं सिद्धः अभवत्. एतत् कथं परस्परविरुद्धः न भवति वा? तस्य विशेषणानि सः ज्ञानी, सः जितेन्द्रियः वा अहं न जानामि. रामः एव जितेन्द्रियः वा चेत् तस्य एतद् व्यवहारं सम्यक् न तिष्ठति भवति अस्मिन् श्लोके इति मम चिन्तनम्. धन्यवादः महोदय. उत्तमः प्रश्नः. अत्र कश्चन विषयः अस्ति. सः ज्ञानी एव. यदि वयं भगवद्गीतां पठामः वयमपि ज्ञानिनः एव भवामः. अस्मासु ज्ञानं भवति. अत्र भेदः कश्चन भवति. वयं तद् द्वितीय अध्याये वयं पठिष्यामः. किञ्चित् अहम् अत्र अवतारयामि. सः तत्र ज्ञानी इति भिन्नं, पुनः ज्ञानम् इति एतद् भिन्नं, ज्ञाननिष्ठा इति भिन्नं भवति. इत्युक्ते स्थितप्रज्ञः इति उच्यते अग्रिम अध्याये. द्वितीय अध्याये उच्यते. अत्र ज्ञानं नाम ज्ञानमस्ति, तस्य ज्ञाने निष्ठा अस्ति वा तस्य, तत्र अर्जुनस्य नास्ति. ज्ञानमस्ति परन्तु ज्ञाने निष्ठा नास्ति इति कारणेन एवं सः अवलम्बते. तथैव तदानीं यदि अग्रिम अध्याये तत्र स्थितप्रज्ञस्य लक्षणं भवति. यदि ज्ञाने निष्ठा भवति चेत् तस्य लक्षणं कथं भवति तदानीं तत्र विस्तारेण वयं पठिष्यामः. अत्र उत्तरं तु अर्जुनस्य ज्ञानमस्ति परन्तु ज्ञाने निष्ठा नास्ति, अथवा सः स्थितप्रज्ञः नास्ति. इत्युक्ते ज्ञानं सः न उपयुङ्क्ते इति अर्थः अत्र. सो इदानीं सः योगी एव परन्तु योगभ्रष्टः अभवत्. योगभ्रष्टः अभवत् इत्युक्ते योगपन्थे इदानीं नास्ति. तस्य बहिः आगत्य एतद् चिन्तनं अत्र किं तत् व्यामोहम् आगच्छति. So here the problem is बुद्धिमोहेन ज्ञानस्य अपप्रयोगः. अस्तु अस्तु, धन्यवादः. Yeah, that is all for today. Thank you all for watching this video online. If you have any queries or if you have anything to share, you can post them in the comment section below. If you like to join the live sessions, you can use the link given in the description to register for the course. Make sure that you meet the prerequisites of this course. And if you like this video, please like and share this video with the others. And let us meet in the next session. Dhanyavadaha.